अस्तु। जयतु संस्कृतं, जयतु भारतम्। अस्तु जयतु संस्कृतं, जयतु भारतम्। आम्। अस्तु। अधुना रापिड् न, भवान् उक्तवान् डेली 3 days। त्री त्री डेस्। वन् अस्तु, सेण्ड् चेलेञ्ज् डे। अहं प्रेषयामि। हा, आम् आमाम्। स्वीकरोतु महोदय। I played, but it's not reflecting. ओ, एवं वा? मै टर्न्। आम्। किं कृतवान्? स्टार्ट्। No, no, no. भवान् Yeah. श्वेतवर्ण। आमाम्। अस्तु। राहुल महोदय, भवान् एव वदतु अग्रे अहं किं करणीयमिति। ई षट् पॉन। ई स्तम्भे हाँ एकवारम् अग्रे वा हाँ द्विवारं वा? एकवार। पुनः स्टार्ट् गेम् इति चिनुत्वा करणीयं वा? न। Your turn. No, no, no. Go in my turn. मै टर्न्। Mhm. परन्तु न दृश्यते यद् वयं कृतवन्तः। ओ, Mm. भवान् अपि कृतवान्। काव्य महोदय, भवती अस्ति वा? आम्, किन्तु मम ओपिनियन्स् न स्वीकरोतु अहं बहु ब्याड् अस्मि चतुरङ्गमध्ये। राहुल महोदयस्य प्रति एव पृच्छतु न, भवान्। अहं इदानीं भवत्याः मास्तु सहायं मास्तु मास्तु, स्वीकरोमि। कृपया भवान् वदतु विन् भवितुम् आवश्यकम्। किं करणीयं काव्य काव्य महोदय? सम्यक् क्रीडति। अहं भवान् जानामि। असत्यं भवती असत्यं वदति। अनृतं न वदतु महोदय, काव्य महोदय। नास्ति महोदय, अहं सर्वदा सत्यमेव ओ, वदामि। अहं एवं वा? बहु ब्याड् अस्मि। ओ, कृपया मम चेस् प्रोफैल् दृश्यतु, तत्र मम स्कोरिङ्ग् अपि बहु कनिष्ठमेव अस्ति। राहुल महोदयस्य ओपिनियन् एव शृणोतु। अस्तु राहुल महोदय, वदतु अग्रे किं करणीयम्? जी अष्ट हयः एफ F6 F षट्। ओ, अश्व हाँ ओके, अत्र वा? हाँ हाँ। यज्ञेश महोदय, अत्र पुनः स्टार्ट् गेम् इति किमर्थम् आगच्छति? भवतः मूव् नन्तरं प्रतिवारं तद् भवति। ओ, भवान् इदानीं 3 डे गेम् ओ, अहं क्रीडन् 10 निमिषं अस्ति खलु? इति यदि करोमि चेत् यद् किमपि वयम् अधुना पर्यन्तं कृतवन्तः तत्सर्वं विनाशः भवति वा? नास्ति नास्ति, किमपि न भवति। हम्म, किन्तु इदानीं भवान् 3 डे गेम् स्वीकृतवान् खलु, तत्कारणात् तत् भवति। हम्म।
यज्ञेश चिन्तयति इति अहं आम्। चिन्तयामि। भवान् अपि अश्वः अग्रे आम्। नेतुं हा, नेतितवान् न, वाट् इस् इट्, नेष्यति, चिन्तनीयम्। ओके, राहुल महोदय। डी सप्तम स्तंभम द्विवर्ग कस्मिन् स्तम्भे? डी डी सप्त डकारे सप्त डी ओ स्तंभम कोण मार्गे स्वीकरणीयं वा? न the pawn ओ d7 अस्तु, द्वौ द्विवारं उत्प्लवनम्। अहं स्टार्ट् गेम् यदि अहं अत्र चिनोमि चेत् किं भविष्यति? नूतनक्रीडा प्रारम्भं भवति। ओ न न न, तद् अहं न चिन्तयामि। गेम स्टार्ट मध्ये अस्ति वा? कुत्र? राइट हैंड बल अबोव स्टार्ट गेम। अबोव स्टार्ट गेम कुत्र अस्ति? 10 मिनिट रैपिड फायर। आम्, अबोव दैट गेम स्टार्ट। गेम स्टार्ट, अत्र द्रष्टव्यं वा? सम्यक्, अस्तु राहुल महोदय। वरुण महोदय, you can also try. ओ एक निमिषम्। नमो नमः श्रीकांत महोदय। श्रूयते वा? राहुल महोदय कृपया वदतु। नमस्ते नमस्ते। नमस्ते। शृणोति वा? आम्, श्रूयते महोदय। धन्यवादः। सी स्तंभम C7 स्तंभम एकवर्गम एकम। First of all, pawn ityukte kim? Can someone please check what is chaturange? What were the names of the pieces? पान् सैनिकः खलु? सैनिकः, सैनिकः एक गजः, अश्वः, उष्ट्रः, राज्ञी, राजा, तावदेव। मन्त्री। अहं श्रुतवान् क्वीन् इति नास्ति। पूर्वकाले चतुरङ्गे वास्तविकतया प्रधानमन्त्री मन्त्री रूपे अस्ति। मन्त्री एव किं वदति, द्वयोः जेण्डर् मध्ये उपकरणं भवति। इट् केन् बि टु ऐदर् टु अ मेल् आर् फीमेल्, सो क्वीन् कुत्र स्थापनीयं? पञ्चमे वा अथवा षष्ठवृत्ते वा? षष्ठवृत्ते, अस्तु। पुनः न दृश्यते। गेम हिस्ट्री और डेली गेम। अधुना दृश्यते। अस्तु, श्रीकांत महोदय, भवान् वक्तुम् इच्छति वा?
राहुल महोदय। श्रीकान्त् महोदय वदतु। मम किं वदति, अहं बिगिनर् उपरि अहमपि प्रारब्धः एव अहं। सर्वे बिगिनर् अस्मि। न यज्ञेशस्य विहाय यज्ञेशेन विहाय सर्वे जनाः प्रारम्भः एव कुर्मः। विहाय इत्युक्ते Vihaya is except that. So when Vihaya is used, you have to use Tritiya Vibhakti is what I remember. Okay, I meant to say I am slightly at an intermediate level. So if I start suggesting, it will get over quickly. No, good. No, then we can try it again. We can try it again. Please suggest. एतत् किञ्चित् अहं प्रिपेर् कृतवान् इति चेत् किं वदति, कामेण्ट्री दत्तवन्तः इति चिन्तितवान्। भवान् कमेण्ट्री भाष्यं दातुम् इच्छति वा? It would have been if I had set up my laptop, but anyway. Okay. You can still give the commentary, Mahoday. Idameva, I mean, etat pure audio is okay. Pure audio is okay, no problem. Focus should be on the screen, and that I'm trying to record. किञ्चित् lag. चिन्ता मास्तु महोदय, चिन्ता मास्तु। अधुना किं करणीयम् इति कोऽपि वदतु। राहुल महोदय वा, काव्या महोदय वा, श्रीकान्त् महोदय वा, कोऽपि वदतु। No, you guys keep playing. I'll see what I can do. अस्तु, राहुल महोदय कृपया वदतु। D5 सैनिकः E4 सैनिकं टेक्स्। D5 सैनिकः पञ्चवृत्ते सैनिकः अस्ति कुत्र? E4 अत्र वा? वीरगति प्राप्तवान् सैनिकः। अधुना किं करणीयम्? राहुल महोदय, भवान् एव मम प्रधानमन्त्री। D8 मन्त्री D8 मन्त्री वा? एतत् तु राजा अस्ति खलु? मन्त्री वा? E8 मध्ये राजा अस्ति, D8 is queen. एतत् मन्त्री। अस्तु, मन्त्री एतत् राजा। You want to do castling? दुर्गः B6 वृत्तं प्रति अत्र स्थापनीयं खलु? कृतवान्। कैसल इत्युक्ते दुर्ग। नवरात्र्याः पञ्चमी अस्ति अद्य। नमो नमः महीन्दन् महोदय। नमो नमः। श्रूयते वा? श्रूयते। सैनिकः अग्रे आगतवान्। राहुल महोदय, अग्रे किं करणीयम्?
अश्वः डी पञ्च वृत्तं प्रति गच्छति। ब वर्गे वा फ वर्गे वा? षष्ठ वृत्ते अश्वः षष्ठवृत्ते डी पञ्च सैनिक श्वे हननं कर्तुं खलु? परन्तु सः अपि वीरगति एव प्राप्नोति। कैंसिल कर्तुं शक्यते वा? ओ, अहं चिन्तितवान् चतुरङ्गे एतत् सर्वं न कर्तुं शक्यते। अस्तु, अन्य किमपि? सैनिकः उपयुज्य सैनिकः मारयिष्यामः वा? श्रूयते वा? ई वर्गस्य वा क वर्गस्य वा? वामतः वा अथवा दक्षिणतः वा? दक्षिणः is right, वाम is left. No, it's mine. वामतः सैनिकः। वामतः वा? अहं वामतः सैनिकः स्वीकृत्य हननं करोमि। यज्ञेश महोदय किं करोति? ओ, यज्ञेश महोदय पलायति। सः नास्ति अत्र, अर्थात् वयमेव विजयी प्राप्तवन्तः। काव्य महोदय कृपया यज्ञेश महोदयं प्रति आह्वानं करोतु। ओ, पुनः आगतवान्। यज्ञेश महोदय, भवान् भयभीतः पलायनं कृतवान् वा? इंटरनेट इश्यू अस्ति। आम्, अहं जानामि, इंटरनेट इश्यू वा अथवा भय वा? अस्तु, भय अस्ति। भवान् एव क्रीडा भवतः what is turn? Let's check that out. If someone can check maybe some of the vocabulary we are coming across, that will be helpful. चरम भवत्याः एव चरम। चरम, भवतः चरम एव, भवतः चरम। और चलनं में भी भवत्याः चलनं आगतमस्ति। अस्तु, धन्योऽस्मि। अग्रे राहुल महोदय, महीधन महोदय, सैनिकः बली वा अथवा अश्वस्य? अहं चिन्तयामि षष्ठवृत्तेः अश्वः यः अस्ति, यदि अहम् अग्रे स्वीकृत्य अत्र स्थापयामि चेत् अश्वस्य पुनः समानरूपेण हननं भविष्यति। एतत् अनरेटेड अस्ति किल? अनरेटेड वा? चैलेंज एव। मम समीपे
400 499 एतत् 400 499 इत्युक्ते किम्? एतत् रेटिङ्ग् अस्ति परन्तु चैलेंज कृतवन्तः किल अहं प्रायशः while you are doing प्रायशः चैलेंज एव कृतवान् खलु? oh but it says 3 days is this a correspondence game or It's a correspondence game, but we are like accelerating it. okay Challenge is what in Sanskritam? uh, end of the किं वदति Anyway, it's our turn. अस्माकं चरम् अधुना कृपया कोऽपि वदतु किं करणीयम् इति। स्पर्धा is competition. Challenge is I challenge you, that challenge. प्रत्याह्वान न जानामि Someone can check, it'll be good. प्रतिस्पन्दना whatever anyway Okay. no why I asked because I don't think it is allowed on either website to seek assistance during a live rated game so Oh no, this is just fun, no? No, it is fun, I know, but if Yagnesh Mahodaya loses and then he reports your account for cheating against us. Oh my God, Yagnesh Mahoday, भवान् एवं कर्तुं My God. इच्छति वा? As long as nobody I reports, didn't I even guess knew this they was won't possible. even bother about it. But it's generally not Yagnesh Mahoday, अहं advisable to. कदापि न चिन्तितवान् Why भवान् is that? एतादृश कर्तुम् इच्छति इति। हाय But it's generally not. But upload करोति वा? हाँ? Upload So what is the right करोति way? If this is the wrong way, No, what he's saying is what is the ideally right in a way? game you should not be taking assistance. I'm asking others, no, for the steps. unrated He's saying that game should not be done. Okay, it doesn't matter. unrated game ಇದು option अस्ति when you are creating a Ahvanam is calling also, no, Mahindan Moday. Yeah, it's Ahvanam. calling, but yeah, it's in a dictionary that two users, I Anya think. kopi shabda asti va? Because it's like calling out also challenging. Calling out. अस्तु. Okay, अग्रे किं करणीयम्? कोऽपि वदतु. No, but Varun Mahoday, are you uploading this online? If Yagnesh Moday doesn't have a problem, I will. No, but that would, if they get to know, it will be a problematic. Chess.com monitors YouTube very closely. Okay, so what do we do then? I don't know if it is allowed. I think it is allowed in correspondence, so it should It's be a okay. 3-day thing, no? It doesn't. Does it really matter 3-day thing? I think correspondence allows assistance. Yeah. But anyway, just putting it out there because if you suddenly So get in that case, Huh. if they come back with any issue, we can always bring it down, right? In that case. Yeah. Ushtraha bahihi स्थापनीयं वा अथवा किं करणीयम्? वदतु. अहम् अश्व एव अग्रे स्वीकरोमि. करोमि किम्? राहुल महोदय आशीर्वादः ददातु. कृतवान्. Can I also give input to the opposite team? I can also give inputs to the opposite team then, in this case. Yeah, why that not? will help me win easily. एतत् hand and brain शृणोति वा किं वदति I guess people would have heard of Samay Raina or someone. Challenge Upahuti. That's nice. Upahuti. अस्तु.
Yagnesh Mahoday. You have been disconnected. Kim abhavat? Please refresh the Refresh the page. page. Okay. Refresh ityukte kim? Punarasthapanam va? Refresh. Ashwah. Oh my god. अस्माकं मन्त्री Mantri is in danger. Danger ityukte navikarana. Nice. Navikarana. Mantri kutra ne कृतवान् राहुल महोदय प्रधानमन्त्री भवान् किं न उक्तवान् किमर्थं न उक्तवान् उष्ट्रः बहिः आगच्छति करोमि किं राहुल महोदय हाँ पलायनम् आवश्यकम् मन्त्री कुत्र स्थापनीयम् चतुर्थवृत्ते एव वृत्त्यामेव वामतः गन्तुम् आवश्यकं वा अथवा किञ्चित् दुर्गस्य प्रति दुर्गं प्रति नेत्वा करणीयं वा श्वेतदुर्गं प्रति श्वेतदुर्गं प्रति वा ओ Anyway, एतत् समयम् अभवत् किं वदति one second. in conventional game va No, the game would have finished 2 moves ago. I didn't tell anything, but क्षणः किं वदति गतः. Maybe after the game you guys can analyze. At the queen, you moved it in one wrong direction. Otherwise, the game was over. Oh, is it? Oh, yeah. Interesting. Kim on the Navami night, नवम्याः चुनोति किल
नवम्याः चरम मध्ये गेम् सम्पूर्णम् अभवत्. You can use the arrow to go back. परन्तु यज्ञेश महोदय दया कारणेन न कृतवान् वा? No, you didn't do it. You had the opportunity to be. एवम् तस्याः अश्वचरं मिस्टेक् आसीत्. You can use that arrow on the below right corner. You can go back. Yeah, you can click on that, or you can use your arrows below. Astu. At the bottom. You want me to go back to the 9th place? Just it will just replay, not take the moves back. अत्र किं find करोतु. For a check, no? No, finish the game is checkmate. Oh, interesting. यज्ञेश महोदय एतत् न दृष्टवान्, परन्तु I guess he saw it now. No, I was aware. I was hoping he does not move the queen. He moved it forward. You can use that arrow on the below. You can see all the steps you have played. If I brought the mantri here, यदि अहं mantri F2 अत्र स्थापयामि चेत् किम् अभवत्? Checkmate वा? We can actually see that steps. Can you click on that arrow in the bottom right? Bottom right? Yeah. Reload? Yeah, click the left arrow. Click on the left arrow. Left no, arrow. No, not that. Previous move. Yeah, that. Yes. It shows what we played until now. So can you keep going back? I will tell you which one. Yeah. अत्र वा? No. Keep going back. The place where you move the queen. No. Can you move forward? That's what ninth move. That's what I'm saying. Ninth move, when you played knight a4, अश्वः a4 गतवती किल, तत्तेव मिस्टेक् आसीत्. knight a4. नेक्स्ट मूव. अत्र अहं किं No, white चरं कृतवान्, knight अश्वः a4. तदनन्तरम् अहम् अन्य okay, let's say I bring the ashwa here. यदि अहम् अश्वः अत्र स्थापयामि चेत् checkmate. Just you have to checkmate न भवति. Keep the queen there where your mouse is. So it was checkmate. Then the राजा अग्रे अपि न आगन्तुं शक्नोति, परन्तु न अत्र स्थापयितुं शक्नोति खलु? No, it is white's turn. So white should have played queen mantri e2 is the move, or knight ashwah. So you're saying this should have gone here, correct? Yeah, but etat white charam kila. So what should the white have done? Either mantri to e2 or knight into knight. Mantri to e2. Okay. And? Or either you can take the knight. It's not a good. Okay, so what happens once this comes to e2? What happens? The f2 is covered. F2 square mate nasti. Because after, if you go one move forward, knight ashwaha a4, what happened in the game? I'll go forward. F2 is now supported by the knight. Knight supports f2. Ashwaha on e4 supports the f2 square. So queen can go to f2, which is checkmate. For me? No, checkmate for the game, of course. You are winning because it is checkmate for you. Okay. But game gets over. Okay. Yeah. Anyway, I don't know that much. Aham jnanam महत्वं नास्ति. Yeah, it is checkmate because the ashwaha covers f2. That's the only reason. हम सम्यक् न जानामि कथं क्रीडे. It's good moves nevertheless. Okay. अहम् अधुना किं करणीयं, किं कर्तुम् आवश्यकं? राहुल महोदय, महीधर महोदय?
सर्वत्र अपायः अस्ति। उपायः ददातु, अपायः तु अस्ति। अश्वस्य समीपे स्थापयामि वा? न, न, ओके। श्वेत अश्वः। आम्। यदि अहम् अग्रे स्वीकरोमि चेत्? अग्रे स्थापयामि। उत्तमम्। हाँ। Bush. सैनिकः अग्रे आगच्छति। अहम् उष्ट्रः षष्टि वृत्त्यां स्थापयामि वा राहुल महोदय? अश्वं D2 प्रति उष्ट्रं हननं करोतु। D2 उपरि। D2 उपरि अस्तु अस्तु, अत्र वा? परन्तु तदनन्तरं सः वीरगति एव प्राप्नोति खलु? किं प्राप्नोति? तस्य हननमपि भविष्यति खलु? एक्स्चेञ्ज् अस्तु भवति। अस्तु, चरकारक मन्त्री अश्वमेध कृतवान्। राहुल महोदय? महीन्दन् महोदय। हाँ, महीन्दन् महोदय, अन्य कोऽपि अपि वक्तुं शक्यते। अहम् एतत् उष्ट्रं बहिः प्रेषयामि वा? यदि अहम् उष्ट्रः अत्र स्थापयामि चेत्? I think maybe in the black side we can take out these bishops and stuff and move forward. कुत्र स्थापनीयम्? एक वदतु महोदय। अहं चिन्तयामि उष्ट्रः अत्र स्थापयामि चेत् किं भविष्यति? Like चतुर्थवृत्त्यां ब वर्गे।
C8 मध्ये bishop अस्ति किल तत् we can move it to like F4 C8 F4 स्थापनीयं वा अत्र just to अत्र yeah just to get the pieces अस्तु moving अस्तु toward राहुल महोदय भवान् अपि अङ्गीकरोति वा काव्या महोदय भवती अपि हम अङ्गीकरोमि अस्तु अहम् अत्र स्थापयामि काव्या महोदय दुर्गायाः स्थितिः दुर्गस्य स्थितिः कथमस्ति भवत्याः चिन्तनं किम् अस्मिन् विषये अहं न अवगतवती दुर्गस्य स्थितिः इत्युक्ते दुर्गस् फोर्ट्रेस् आं भवतः दुर्गस्य स्थितिः इदानीं सम्यक् एव अस्ति ओ श्रुतवान् वा यज्ञेश महोदय I already left once by fear. Now what should I do? भयकारणात् भवान् पूर्वमेव पलायनं कृतवान् आम् fear is real. ओ भवान् क्रीडा क्रीडितवान् इति भाति किम् अभवत् किम् अभवत् पुनः ओ अस्तु राहुल महोदय महीन्दर महोदय काव्या महोदय यदि अहम् उष्ट्रः षष्ठ वृत्त्यां स्थापयामि चेत् black Rani A3 to C1 प्रधानमंत्री मंत्री A3 to C1 C1 ओ अग्रे अत्र अत्र स्थापनीयं वा checkmate अत्र राणी अस्ति किल राणी अस्ति I thought the bishop is on the black okay द्वौ मन्त्रौ स्तः no not mantri no it's कविः कवयः द्वौ मन्त्री स्तः मंत्री नौ ओ इज इट मंत्री नौ हाँ मंत्रिन शब्दाय ओ मन्त्रिन् वा अस्तु अस्तु हाँ अस्तु मन्त्रिणौ द्वौ मन्त्रिणौ स्तः किं करणीयं shall we
F8 उष्ट्रः अपि उष्ट्रः कुत्र? D6 डकारान्त षष्टि अत्र एव खलु? हा खादितवान्। एतत् अश्वः शाकाहारी नास्ति, उष्ट्र खादितवान्। अस्तु, अधुना किं करणीयम्? Now the black move, right? Yes. इदानीं कृष्णवर्णस्य चरम्। राहुल महोदय, काव्या महोदय, महींदर महोदय, सभायां त्रय मन्त्रिणाः सन्ति वा? It's मन्त्रिन्, so what is it? मन्त्रिणः वा? मन्त्रिणः। त्रयः मन्त्रिणः सन्ति सभायां। नास्ति, अहं केवलं प्रेक्षकी अस्मि। अहं मन्त्री नास्मि। प्रेक्षिका वा? This is very unfair. This is expert versus beginner. 4 experts versus beginner. What is unfair in Sanskrit? अग्रिमवारं भवान् किं सभायाः जनाः स्वीकरोतु। What is unfair in Sanskrit? Good question. कोऽपि दृष्ट्वा वदतु, अहमपि अन्वेषणं कृत्वा वदामि। कृष्णवर्णस्य चरमस्ति, वदतु किं करणीयम्? अहं दुर्गः स्वीकरोमि वा? उष्ट्रः B4 उष्ट्रः बवर्गस्य चतुर्थ। अस्तु, अत्र वा? हा अटैक् इत्युक्ते दुराक्रमण। अटैक् इस् दुराक्रमः वा? हा, दुराक्रमण। ओके, अथवा समत्व इत्युक्ते इक्वालिटी, असमत्व इनइक्वालिटी, अनफेयर। असमर्थ वा? असमत्व, समत्व असमत्व। समत्व, असमत्व।
अश्वः दुर्गस्य समीपे आगच्छति। चेक् अस्ति। दुर्गः करणीयं वा? हा, वामतः वा? वामतः एव कर्तुं शक्यते खलु? What should I do? Should I place it here? It will automatically happen, or how does it work? I can't do a check, a castle when it's a check, is it? Yes, you can't. I learned something new today. Okay. Raja अग्रे गच्छति चेत्? न, श्वेतमन्त्री श्वेतमन्त्री तु अत्र अस्ति खलु? Now, why can't you just using that phone and kill the host? हाँ, phone. सैनिकः उपयुज्य अश्वस्य हननम्, एवं वा? ओ, राजा बहिः आगच्छति। किमर्थम्? श्वेतमन्त्री मन्त्रिणम्। I'll have to check the mantri. Okay. I have Sanskrit Abhyas website open. So. Nice. Let us know what it is. Mantrinam. द्वितीया विभक्ति. Mantrinam. Okay. Mantrinam प्रति आगच्छति. परन्तु किमर्थम्? हननम्. Like we can take the white queen. Okay. श्वेतवर्णस्य प्रधानमन्त्री वयं हननं कर्तुं शक्नुमः उष्ट्रस्य उष्ट्रम् उपयुज्य वा? हाँ. श्वेतवर्णस्य कृते उष्ट्रः अस्ति द्वौ गजौ, कृष्णवर्णस्य कृते द्वौ गजौ एक अश्वः। अधुना पर्यन्तं समानमेव दृश्यते खलु? नास्ति वा? नास्ति, भवतः समीपे मन्त्रिणम् अस्ति खलु? ओ, अहं मन्त्री, प्रधानमन्त्री अहं विस्मृतवान्। राहुल महोदय क्षम्यताम्। किं करणीयं? महिन्दन् महोदयः वदितुं शक्यते। महिन्दन् महोदय भवान् एव वदतु।
राहुल महोदय भवान् एव वदतु। कृष्ण मन्त्रिणं B4 उपरि एकनिमिषम्।